కృపకు పాత్రులు కండి. ఇప్పుడు మేము సంకల్పం చెప్తాము. మీరు మనస్సులోనే అమ్మవారిని ధ్యానించుకుంటూ మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి యొక్క గోత్రనామములు కూడా స్మరించుకుంటూ అమ్మవారిని ప్రార్థించండి. శ్రీ గురుభ్యో నమః. హరి ఓం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. యశ్వద్రవక్తాక్ష పారిసజ్జాపరిషితం విఘ్నం నిఘ్నం చ దదతం విశ్వక్షేణం సమాక్షయే. గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తి శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భరతవర్షే భక్తఖండే మేరోః అశ్విన్నమర్తమానే వ్యవహారకే చాంద్రమానేన ప్రభవాదిజత్తి సంవత్సరాణాం మధ్యే శ్రీ క్రోధీనామ సంవత్సరే ఉత్తరాయణే గ్రీష్మ ఋతు జ్యేష్ఠమాసే కృష్ణపక్షే అమావాస్యాయాం వాసరః వాసరస్సు భృగువాసరస్థాయాం శుభనక్షత్ర ఆరుద్రా నక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం శ్యాం శుభదితో శ్రీ భగవతాజ్ఞాయా భగవత్కైంకర్య రూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీ భోగ శ్రీనివాస సమేత శ్రీ పద్మావతీ దివ్య శ్రీ చరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమశ్రీరవీర విజాయిరారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం మనోవాంఛతాబలపున్నబలసిద్ధ్యర్థం రాజద్వారే సర్వకార్యానుకూల సిద్ధ్యర్థం దీపద్మావతి పరిపూర్ణకటాక్ష సిద్ధ్యర్థం దీపద్మావతి దివ్యశ్రీ చరణారవిందయోః ప్రాతకాల లక్ష్మీ ప్రాతకాల కళ్యాణోత్సవంగా ఆచార్య ముఖేన కారయిష్యే. सारा घर खाली करने के लिए बढ़िया है। देखो ऐसा कुछ भी नहीं है और मेरा ऐसा कोई प्लान नहीं है। तुम प्लीज यहाँ से चले जाओ। ॐ नमो भगवत्यै दिव्यसुन्दरविग्रहायै नमो నమః. శుభోదయం. శుభాన్ని అందించేటువంటి శ్రీ క్రోధినామ సంవత్సరం, ఉత్తరాయణం, గ్రీష్మ ఋతువు, ఆషాఢమాసంతో కూడినటువంటి అమావాస్యా తిథితో కూడినటువంటి జ్యేష్ఠమాసం ఆనందాన్ని కలిగిస్తూ సమస్తమైన భక్తులకు శుభాన్ని అందిస్తున్నటువంటి అమ్మవారి యొక్క దివ్యమైనటువంటి అనుగ్రహాన్ని అందించేటువంటి శుభక్షణాలు. మా మాతృమూర్తి, మీ యొక్క దయా విశేషం చేత మా యొక్క జీవితాలు చక్కగా కావాలని ప్రార్థిస్తుండగా భగవతిని అదిగో అమ్మవారు ముగ్ధమోహన స్వరూపురాలై పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి చక్కగా స్వామివారి యొక్క అద్భుతమైనటువంటి కరుణా కటాక్షాన్ని సమస్త భక్తులకు అందివ్వడానికి సన్నద్ధమైనటువంటి శుభక్షణాలు. సుస్నాతాం పుష్పసురభికుటిలాలకబంధనాం పూర్ణేందుబింబవదనాం అర్ధచంద్రలలాటికాం. చక్కగా మాతృమూర్తి పాంచరాత్రాగమ విధానంలో ఉదయం నుంచి అనేక విధాలైన సేవా విశేషాలను నిర్వహించుకొని పద్మ పుష్పాల చేత పరిమళభరితమైన జలాలతో అభిషేకాన్ని భక్తులు నిర్వహించగా కైంకర్యపరులు చక్కగా స్వీకరించి అందమైనటువంటి శిరోజాలు ముంగురులు గాలికి చక్కగా ఎగురుతుండగా విశాలమైనటువంటి నుదుటి భాగంతో కూడినటువంటిదై చక్కనైనటువంటి అందమైనటువంటి బొట్టు చుక్క మెరుస్తూ ఉండగా కళ్యాణ చుక్కను బుగ్గన ధరించినటువంటిది పూర్ణేందు బింబవదన పూర్ణ చంద్రుడుగా వికసిస్తున్నటువంటి ముఖ శోభతో వెలుగుతున్నటువంటి ఆ దివ్యమూర్తి అదిగో. స్వర్ణ సింహాసనం మీద సమస్తమైనటువంటి భక్తులను అనుగ్రహిస్తూ స్వామి సాక్షీభూతంగా ఉండగా తమ యొక్క నిత్యక తిరుకల్యాణాన్ని నిర్వహించుకుంటూ ఉన్నారు. కైంకర్యపరులు జయాసూత్రవతి సమేతంగా అదిగో స్వామివారి యొక్క సహచరుడైనటువంటి ఆ విశ్వక్సేనుని యొక్క ఆరాధన నిర్వహించారు. అద్భుతమైనటువంటి స్వస్తి పుణ్యాహవచన మంత్ర విశేషాలతో శాంతిరస్తు పుష్టిరస్తు తుష్టిరస్తు వృష్టిరస్తు ఆయుష్యమస్తు ఆరోగ్యమస్తు ఆచంద్రార్కం వంశాభివృద్ధిరస్తు అంటూ స్వామివారి యొక్క దివ్యమైనటువంటి భావ పరంపరా విశేషాలు మంత్రాలుగా ప్రకాశిస్తుండగా అటువంటి మంత్ర విశేషాలతో చక్కగా సమస్త భక్తులను ఆశీర్వదిస్తూ కైంకర్యపరులు అదిగో స్వస్తి పుణ్యాహవాచన విశేషాన్ని నిర్వహించి ఆ భగవతి యొక్క కరుణా కటాక్షం కలిగేటట్లుగా ఆ కళ్యాణ విశేషాన్ని నిర్వహిస్తున్నారు. అమ్మవారి యొక్క దివ్య వైభవ విశేషాన్ని కనులారా దర్శించి అదిగో మంగళతూర్య నాదాలతో అమ్మవారిని సేవిస్తున్నారు. గోవింద. పునంద విశ్వ ఆయవః జాతవేద పవిత్రవత్ పవిత్రేణ పునాహిమ శుక్రేణ దేవదేద్యతే అగ్నాక్రత్వా క్రతో గుమ్రణో యత్తే పవిత్రమక్షిషే అగ్నామితమంతరా బ్రహ్మదేన పుణేమహే భాభ్యాం దేవసవితః పవిత్రేణ శివేన చ ఇదం బ్రహ్మ పుణేమహే ఏష దేవే పుణతే దేవ్యాగాత్ యస్య బహ్వే స్తన్వో వేదభ్రష్టాః తయా మదందసుధమాద్యేష అయజ్ఞస్యామపతయోరయేణాం ఐశ్వానరో రశ్మిభర్మా పుణాతు పాదప్రాణేన శిరోమయో భూః యా వా పృథివే వయసా వయోభిः ఋతావరే యజ్ఞే మా పుణేతాం బృహద్భ్యः సవితస్త్రిభిः పరిశేష్టైర్దేవమన్మభిः అగ్నే దక్షైः పునాహిమాం తేన దేవా అపునత తేనాపో దివ్యంగశः తేన దివ్యేన బ్రహ్మణా ఇదం బ్రహ్మ పుణేమహే యః పావమానే రధ్యేతే ఋషిభిः సంవృతం రసం సర్వగం సపోతమస్నాతి సుదితం మాతరిష్వనా పావమానేర్యోऽధ్యేతి ఋషిభిः సంభృతగుం రసం తస్మై సరస్వతే దుహే క్షేరగుం సత్పర్మదోదకం పావమానే స్వస్తయనే సుదుర్గాహి పయస్వతే ఋషిభిः సంభృతో రసः బ్రాహ్మణే సుమృతకం హితం పావమానేర్దిశంతు నః ఇమం లోకమథో అమం కామాన్ సమర్థయంతు నః దేవైర్దేవై సమాభృతాः అవమానే స్వస్తయనే సుదుర్గాహి ఘృతశ్చుతः ఋషిభిः సంభృతో రసः బ్రాహ్మణే సుమృతకం ఇదం येन దేవా పవిత్రేణ ఆత్మానం మునతే సదా తేన సహస్రధారేణ పావమాన్య పునంతు మా ప్రాజాపత్యం పవిత్రం శతోద్యామకం హిరణ్మయం తేన బ్రహ్మవిదో వయం పోతం బ్రహ్మ పుణేమహే ఇంద్రసునేతే సహమా పునాతో సోమస్వస్త్యావరుణ సమేచ్ఛా యమో రాజా ప్రవృణాభి పునాతు మా జాతవేదామోర్జయంత్యా పునాతో భూర్భువః సువః తచ్చంయోరావృణేమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దేవే స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం భేషజం షణ్ణో అస్తు ద్విపదే షణ్చతుష్పదే. ఓం శాంతి శాంతి శాంతి. కామధరాణం భూయాద్ అగ్నార్భస్మాస్యగ్నేః పురేషమసే యతస్థపరిచిత ఊర్ధ్వజతశ్రయధ్వం అయజ్ఞసో అగ్నర్యస్మిన్ స్వామమింద్రసుతం జఠరే వావసానః సహస్రయం వాజమత్యన్న సప్త్యజ్ఞసవాన్ సంస్తోయసే జాతవేదః అగ్నయత్తే ద్వివర్చపృథివ్యాం యదోషధేష్వప్స్వాయ జత్ర येनान्तरिक्षमुर्वाददन्तत्तेजः सभानुरार्णवो नृचक्षाः। अग्ने दिवो अर्णमच्छाजिगास्यच्छा देवाौ ओजिषेधित्याये यारोः जने परस्तात् सूर्यश्च याश्चावस्तादुपतिष्ठन्त आपाः पुरेष्यासो अग्नयः प्रावणेभिः सजोषसः सुगन्धां यज्ञमद्रुहो नमिवा इषो महेः विलामग्नपुरुदग्नसज्ञसनङ्गोष्वश्वत्तमग्न हवामानाय सधा स्यान्न सोमस्तनायो विजावाग्नः साते सुमतिर्भूत्वस्मै अयं ते यो नृत्ययो यतो जातो अरोजथाः तञ्जानन्नग्न आरोहाधानोऽवध्वयारयम् चिदासितया देवतायाङ्गिरस्वध्रुवासे परिचिदासितया देवतायाङ्गिरस्वध्रुवासे लोकं प्राणच्छद्रं प्रणाथोऽसे दध्रुवा त्वम् इन्द्राग्ने त्वा बृहस्पतिरश्मिन् यो नाशेषदन् ता अस्य सोददोहसः स्वामग्श्रेणन्ति प्रश्नायः जन्मं देवानां विशस्त्रिष्वारोचने दिवः इन्द्रं विश्वा अवेवृधन् समुद्रव्या च सङ्गिराः तथेदामग्नरथेनां वाजानाज्ञसत्पादिं पतिं समेतज्ञसङ्कल्पेधाज्ञसम्प्रेयोरोजिष्णो सोमनस्य मानौ ईशमोर्जमभिसंवसानौ संवामनाज्ञसि सम्प्रदा समोचित्तान्याकरम् अग्नेपुरेष्याधिपा भवत्वन्न ईशमोर्जं यजमानाय धेः अग्ने त्वं पुरेष्योरयमान् पुष्टिमाौ आसे शिवा कृत्वादिशः सर्वा स्वं योनिमिहासदः भवादन्नः समानसौ सचेतसा अरेपसौ मा यज्ञज्ञसेष्टं मा यज्ञपादिं जातवेदसौ शिवो भावतमद्यनाः माते वा पुत्रं पृथिवे पौरेष्यामग्निग्श्वे योना अभारुघा तां विश्वैर्देवैर्ऋतुभिः संविधानः प्रजापातिर्विश्वकर्मा विमुञ्चतो असन्वन्दमय जमानमिच्छस्तेनस्तेत्यामन्वेहितस्कारस्य अन्यमस्मदिच्छसात इत्यानमो देवे निररते तुभ्यामस्तु नमस्सुते निररते दिग्मते जोयस्मयं विचृता बन्धमेतम् यमेन त्वं यम्यासं विधानोत्तमेनागे अधिरोहयैनम् यस्यास्ते घोर आसञ्जहोम्येषां बन्धानामवसर्जनाय यां त्वाजनो भूमिरिति प्रमन्दते निररतिं त्वाहं परिवेद विश्वतः इन्दे देवे निररतिराबबन्धवासं ग्रीवास्वाविधृत्यम् तन्ते विश्याम्यायोषो नमध्यातथैतं पितुमध्यप्रसोतः नमो भूत्यै यदञ्चकार निवेशनसङ्गमानो वशोः नाम विश्वारूप विचष्टे सजेभिः देव एव सविता सत्यधर्मेन्द्रो न तस्थौ समरे पाथेनाम् सेरायुञ्जन्ति कवयो युगाविदण्डते पृथक् धीरा देवेषु सुम्नया युनक्तशिरावियुगतनुद्धं कृते यो नो वपतेह बीजम् गिराजसृष्टिः सभारा असन्नो नेदेय यत्सृण्यः पक्वमेयात्। सुनज्ञा सुफाला विकृषन्तु भूमिज्ञा सुनङ्केनासा अभियन्तु वाहैः सुनासेना हविषा दोषमानासु पिप्पला ओषधे कर्तमस्मे घृतेन सेता मधुना समज्यतां विश्वे अर्देवैरणोमदामरुद्भिः ऊर्जस्वते पयसा पिन्वमानास्मान् सेते पयसा व्याववृत्स्व लाङ्गलं पवेरवत् हृषवज्ञ सोमपित्सर तदुत्पतिग्रामविं प्रभर्यं च पेवरें तद्रथवाहनां कामं कामदुघे दुःखमित्राय वरुणाय च इन्द्रायाश्वभ्यां पोष्णे प्रजाभ्य ओषधेभ्यः विमुच्यध्वमग्न्या देवयाना अगन्मतमासस्पारमस्यां ज्योतिरापामा सजोरब्धो अयावोभिः सजोरुषा अरुणेभिः सजोषसा अश्विनादज्ञसोभिः सजो सोरयतसेन सजोर्वेश्वानरैलया घृतेन स्वाहा। या ओषधिः पूर्वा जाता देवेभ्यस्त्रयुगं पुरा मनेन बभ्रूणा महज्ञशतं धामानि सप्त च शतं वो अम्बधामानि सहस्रमुतवोरुहाः अधा शतक्रत्वो यूयमिमं मे अगदं कृता ओषधे प्रते गृभ्णेत पुष्पापदे प्रशोभरेः अश्वा इव सजत्वारेर्वेरुधपारयिष्णवाः ओषधिऋते मातरस्तद्वो देवेरुपब्रुवे सनयमश्वङ्गां वासो आत्मानन्तव पुरुषा अश्वत्थेवो निषदानं पर्णेवो वसतिष्कृता गोभाज इत्युलासधयत्सनवधपुरुषं यत्रौषधे समग्मादराजानः समेता इव प्रसवुच्यते विषग्रक्षोहामेव जातनः अश्वावते सोमावते जयन्ते मुदोजसम् आवेत्स्य सर्वा ओषधेरश्मा अरिष्टदादये उच्छुष्मा ओषधीनां गावो गोष्ठादिवेरते धनज्ञासनिष्यन्ते नामात्मानन्तव पुरुषान् निष्क्रतर्नाम वो माधाधो यो यज्ञस्थनिष्कृतेः सेराः पातत्रने स्तनयदामयति निष्कृथा अतिविश्वाः परिष्ठास्तेनयेव व्रजमक्रमः ओषधे प्राचुच्यवुर्यत्किञ्च तन्वोरपाः यदि मा वाजयन्नहमोषधेर्हस्ता आदधे आत्मा यक्ष्मस्य नश्यति पुराजेव गृभो यथा यस्यौषधे प्रसर्पथाङ्गमङ्गं परस्परः ततो यक्ष्मं विबाधध्व उग्रो मध्यमशेरेव साकं यक्ष्मप्रपातचाशेन किकिदेविना साकं वातस्य ध्राज्या साकर्णस्य निहाकया अन्यावो अन्यामावत्वन्यान्यस्या उपावता ताः सर्वाः संविधाना इदं मे प्रावता वचाः याः फलिनेर्या फला पुष्प याश्च पुष्पिनेः बृहस्पति प्रसोतास्तानो मुञ्चन्तग्रहसः मुञ्चन्तो मासपथ्यादथो वरुण्यादुता अथो यमस्य पड्वेशात् सर्वस्माद्यवकल्पिषात्। अवयते स्वमापदं दिवोषधयस्परे यं देवमश्नवामहेन सरिष्याति पुरुषः या ओषधे सोमराज्ञर्बह्वे सतवे चक्षणाः तासामसि त्वमुत्तमारङ्गमाय सग्नहृदे या ओषधे सोमराज्ञर्विष्ठेदा पृथिवी मनो बृहस्पति प्रसोदा हस्ये संदत्तवीर्यम् याश्चेदमोपसन्वन्दयाश्च दूरं परागताः सर्वाः सङ्गत्य विरदोऽस्ये संदत्तवीर्यम् आसयत्रे बलासस्यार्षस उपजितामसे अथो सतस्य यक्ष्माणां पाकारोरसिनाशने आवोरिषत्खनिदायस्मै खणामिवः द्विपच्च दुष्पदस्माकज्ञ सर्वमस्तनातुरम् ओषधयः संवादन्ते सोमेन सह राज्ञा यस्मै कृणोति ब्राह्मणस्तज्ञराजन् वारयामसे त्वां गन्धर्वाघ्रनग्रस्तामिन्द्रस्तां बृहस्पतेः त्वामोषधे सोमो राजा विद्वान् यक्ष्मादमुच्यत त्वमुत्तमास्योषधे तव वृक्षा उपस्थयः उपस्थिरस्तु सोऽस्माकं यो अस्माँ अभिदासति मामाहिज्ञसेर्जनिताय पृथिव्याय वादिवज्ञसत्यधर्मां व्यानट् कश्चापश्चन्द्रा प्रथमो जजान कस्मै देवाय हविषा विधेमान् अभ्यावर्तस्व पृथिवी यज्ञेन पयसा सह पपान्ते अग्निरेषितो आरोहत् अग्ने यच्च शुक्रं यच्चन्द्रं यत्पोतं यच्च यज्ञियम् तद्देवेभ्यो भरामसि ईशमोर्जमहमित आदमृतस्य योनिं महिषस्य धाराम् अवागोरविषत्वातनोषजहामिषेदिमनेन ममेवाम् अज्ञातवश्रवो वयो महिव्राजन्ते अक्षयो विभावसो बृहद्वानासवसा पाजमुग्ध्यं दधासि दासुषे कवे पावकवक्ता शुक्रवक्ता अनोनवर्चा उदयर्षिभानुना पुत्रो मातरा विचरण्यपावस्य प्रणक्षरोदसे उभे भोज्योनपाज्जातवेदस्वसस्य धर्मं दस्व वेदभर्हितः भोरे वर्पसक्षेत्रोदयो वामजाताः रज्जन्नग्ने प्रथयस्व जन्तुभिरश्मेर सदस्य वपुषो विराजस्य प्रणक्षे समसङ्कृतम् निष्कर्तारामत्परस्य प्रचेदसंक्षयं दग्धसादसमहः रातिं वामस्य सुभगां महेमिषं दधासि सानसिग्रयं कृतावानं महेशं विश्वदर्शतमग्न्यज्ञ सुम्नाय दधिर पुरोजनाः श्रुत्कार्णज्ञ सप्रथस्तमं त्वा गिरादेव्यं मानुषायुगा आप्याय स्वसमे दुदे विश्वतस्वामवृष्ट्यं भवावाजस्य सङ्गथे सन्धे पयाज्ञसि समोयन्तु वाजा। संवृत्यान्यभिमादिषाः आप्यायमानो अमृताय सोमदिवे श्रवाग्यसुत्तमाने धिक्वा आप्याय स्वमदिन्तम सोमविष्टेभिरज्ञ शुभिः भवान सप्रथतमः सखा वृधे आदेवत्सोमनायमत्परमाच सधस्थात् अज्ञात्वां कामया गिरां त्वभ्यन्ता अङ्गिरस्तमविश्वास्वक्षतया पृथक् अग्ने कामाय मेरे अग्नः प्रियेषु धामसु कामो भूतस्य भव्यस्य सम्राले गोविराजति। मये गृह्णां यज्ञेः अग्निज्ञराय स्फोटाय सुप्रजास्त्वाय सुवीर्याय मामो देवताः सजन्ताम् अपां पृष्ठमसि योनिरग्नः समुद्रमभितपिण्डमानम् वर्धमानो महा आच पुष्कर दिवो मात्रय वरुणा प्रधस्व ब्रह्म जज्ञानं प्रथमं पुरस्ताद्विषे मदस्वरुचो वेन आवह स बुध्न्या उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवाह हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेक आसीत्। उदाधार पृथिवेन्द्यामुते मां कस्मै देवाय हविषा विधेमाम् द्रप्सश्च स्कन्दपृथिवे मनुद्यामिमं च योनिमनुयश्च पूर्वाः समानयोनिमनो सञ्चरं दन्द्रप्सञ्जोहोम्यनो सप्तहोत्राः नमोऽस्तु सर्पेभ्यो ये च पृथिवे मनो ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः। या एषा वो यातु दानानां ये वा वनस्पतिर्गरणो ये वा वटेषु शरदे तेभ्यः सर्पेभ्यो नमः। ये वा मे रोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्स्वसदस्कृतं तेभ्यः सर्पेभ्यो नमः। कृणुष्ववाजप्रसेदिन्न पृथ्वे याहि राजेवामवां इभेन त्रिष्वे मनःप्रसेदिन्द्रो नानोस्तासि विद्य रक्षसस्थपिष्ठैः तव भ्रमासा आशुया पदन्त्यनस्पृशधृषत शोषोचानः तपोज्ञस्यग्ने जुह्वा पतङ्गानसन्दितो विसृज विश्वगुल्काः तदिस्पशो विसृजतोर्नेतमो भवापायुर्विशो अस्या अदब्धः यो नो दोरे अघशग्नसो यो अन्त्यग्ने माकष्टे व्यधिरादधर्षेत् उदग्नतिष्ठ प्रत्यातनुष्वन्यमित्रा ओषधादिग्महेत् यो न अरातिज्ञसमिधानचक्रे नीचादन्ध्यक्ष्यतसन्न शुष्कम् ऊर्ध्वो भव प्रतिविद्यात्यस्मदाविष्कृणुष्व देव्यान्यग्ने अवस्थिरातनु हि यातु जूनाञ्जामि मजामि प्रमृणे ह्यशत्रोः अग्नेष्ट्वा तेजसा साधयामि अग्निर्मोर्ध्वाय। ऊर्ध्वादिवत्ककुत्पतिः अयम् अपाग्रदाग्रसि जन्वते इन्द्रस्य तौजसा साधयामि भवो यज्ञस्य रजसश्च नता यत्र नियोध्यः स च शिवाभिः दिव्यदानं दधिष स्पर्श जिह्वामग्नचकृष हव्यवाहम् ध्रुवासे धरुणास्त्रदा विश्वकर्मणा मा त्वा समुद्रवद्वादेन्मासो पर्णो व्याध्रमाणा पृथिवेन्द्रग्रह प्रजापादे त्वा साधयत्वपां पृष्ठे समुद्रस्य मन् व्यचस्वतें प्रथस्वतें प्रथस्व पृथिव्यासे भोरासे भूमेरस्य तेतिरसे विश्वधाय विश्वस्य भुवनस्य धर्त्रे पृथिवे यच्छ पृथिवेन्द्रग्रह पृथिवे माहिज्ञसेः विश्वस्मै प्राणायापानाय व्यानाय दानाय प्रतिष्ठाय चरित्राय अग्निष्माभिपादमह्या स्वस्त्याच्छर्दिषा सन्दामेनतया देवतयाङ्गिरस्वध्रुवासेदा काण्डात् काण्डात् परोहं दे परोषः परुषस्परे एवानो दोर्वे प्रतनुसहस्रेण शतेन च या शतेन प्रतनोषे सहस्रेण विरोहसे तस्यास्ते देवेष्टके विधेम हविषा वयम् यास्ते अग्ने सूर्यरुचो दिवमातन्वन्ते रश्मिभिः ताभिर्नो अद्य सर्वाभिरुचजनायनस्कृधि यावो देवाः सूर्यरुचो गोष्वश्वेषु इन्द्राज्ञेताभ्यः सर्वाभिरुचन्नो धत्त बृहस्पते विराट् ज्योतिर्धारयत् स्वराट् ज्योतिर्धारयते प्रजापतिष्ट्वा साधयत्वपां पृष्ठे समुद्रस्य मन् प्रजापतिष्ट्वा साधयतु पृष्ठे पृथिव्या ज्योतिष्मते विश्वस्मै प्राणायापानाय यानाय विश्वं ज्योतिर्यच्छ अग्निष्टेऽधिपतिस्तया देवतयाङ्गिरस्वध्रुवासेदा मधुश्च माधवश्च वासन्तिका ऋतो अज्ञानन्दश्लेषासे कल्पेदान्या वा पृथिवे कल्पं दामापौषधय कल्पं तामग्नयः पृथङ् मम ज्येष्ठ्याय सौरादाः ये अग्नयः समानसोऽन्तराद्या वा पृथिवे इमे वासन्तिकारतो अभिकल्पमानो इन्द्रमिव देवा अभिसंवेशन्तया देवतयाङ्गिरस्व ध्रुवेसे ततम् अशाह्लासि सहमाना सहस्वानाते सहस्वप्रतनायतः सहस्रावीर्यासि सामाजिन्वा सहस्वेमाभिभाते सहस्वप्रतनायतः सहस्व सर्वं पाप्मानज्ञ सहमानास्योषधे मधुवादारदायते मधुक्षरं विसन्धवः माधेर्नस्तन्तोषधीः। मधुनक्ता मुतोषसो मधो मत्पार्थे भग्नरजाः मधुद्यौनस्तु नः पिता मधो मां वनस्पतिर्मधो मां अस्तु सूर्याः माद्वेर्गावो भवन्तु नः अपाङ्गं भंसेदमा त्वा सूर्योभिताप्सेन् माग्नर्वैश्वानरः अच्छन्नवक्ता प्रजा नवेक्षस्वानुत्वा दिव्यावृष्टः सचताम् सामुद्रान् समासृपत्स्वर्गानपाम् पदर्वृषभयष्टाकानाम् पुरेशं वसानः सुकृतस्य लोके तत्र गच्छ यत्र पूर्वे परेतोः महेद्योः पृथिवे च नयमं यज्ञं मे मिक्षताम् पिप्रतान्नो भरेमभिः विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा ध्रुवासे धरुणे त्वजज्ञ प्रथममेभ्यो योनिभ्यो अधिजातवेदोः सगायत्र्या त्रिष्टुभानुष्टुभा देवेभ्यो हव्यं महत प्रजानन् राये रामस्वदासे द्युम्न ऊर्जे अपत्याय सब्रालसि स्वरालसि सारस्वतोत्तोत्सोप्तवताम् अग्नयुक्ष्वाहि एतवाश्वासो देवसाधवाः आरम्भं मन्यवे युक्ष्वाहि देवहोतमां अश्वां अग्नरथिरेव निहोता पूर्यस्रदः सम्यक् श्रावन्ते। ॐ नमो भगवत्यै कल्याणकान्तायै नमो नमः। कुन्दकुट्मलदन्ताळिं बन्धूकाधरपल्लवां దర్పణాకార విమలకపోలద్వితయోజ్వలాం. చక్కగా మల్లె మొగ్గల్లాంటి అందమైనటువంటి పలువరుసతో తళుక్కున మెరిసేటట్లుగా చిరునవ్వులు చిందిస్తున్నటువంటి మాతృమూర్తి మంత్రమూర్తి పద్మావతీదేవి అదిగో బంధూక పుష్పం యొక్క కాంతితో వెలుగుతున్నటువంటి అందమైన పెదవులతో అమ్మవారు చక్కగా భగవానుని యొక్క దివ్యమైన సౌందర్యం తన యొక్క అద్దాల్లాంటి చెక్కిళ్ళ మీద ప్రతిఫలించేటట్లుగా చిరునవ్వులు చిందిస్తూ ఉన్నటువంటి తల్లి మీకు నమస్సుమాంజలు అంటారు. దర్పణాకార విమల కపోలద్వితయోజ్వలం. అమ్మవారి యొక్క రెండు చెక్కిళ్ళు కూడా అద్దాల్లాగా మెరిసిపోతూ చక్కగా స్వామి మాంగళ్యధారణ చేస్తున్నప్పుడు ఆయన యొక్క ముఖ సౌందర్యం అద్భుతంగా ఆ చెక్కిళ్లలో ప్రతిఫలించేటట్లుగా చక్కగా అందంగా ఉందట. అందమైనటువంటి రత్నాలు పొదిగినటువంటి కమ్మలు ధరించినటువంటి చెవులతో రత్నతాటంక కలిత కర్ణద్వితయ సుందరా కమ్మలు మెరుస్తున్నటువంటి చెవులతో మాంగళ్యం శుభాన్ని కలిగించేటువంటి ఆభరణాలను చక్కగా ధరించి మాంగళ్య కాంతగా శంఖంలాంటి మెడతో స్వామివారి యొక్క అనుగ్రహ సూచకమైనటువంటి మాంగళ్య ధారణను స్వీకరిస్తున్నటువంటి మీకు నమస్సుమాంజలు అంటూ అమ్మవారి యొక్క మనోహరమైనటువంటి రూప సౌందర్య సౌభాగ్యాన్ని చక్కగా మహాత్ములైనటువంటి భక్తులు మహర్షులు దర్శించి అమ్మవారిని కీర్తిస్తుండగా పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి చక్కగా ఇక్కడ స్వామివారి యొక్క ఆజ్ఞానుసారం అమ్మవారు మాంగళ్య రూపంలో చక్కగా అన్ని విధాలైనటువంటి సేవలను స్వీకరించి అదిగో మాంగళ్య ధారణ స్వీకరిస్తున్నారు. జ్యోతిష్మాగ్యస్తేజస్వానాథమగ్యస్తపన్నమితపన్న రోచన రోచమాన శోభన శోభమాన కళ్యాణ. इत्यन्नपते अन्नस्यानः देहि अनमीवस्या शुष्मिणः प्रेति प्रदातारमिति प्रदातारं तारिषः ऊर्जं नः देहि द्विपद इति द्विपदे चतुष्पद इति चतुः पदे उदुति ऊ त्वा विश्वे देवाः अग्ने भरन्तो चित्तिभिरिति चित्तिभिः सह नः भव शिवतम इति शिवतमः सुप्रतीक इति सुप्रतीकः विभावसुरिति विभावसुः प्रेति इत अग्ने ज्योतिष्मान् याहि शिवेभिः अर्चिभिरित्यर्चिभिः त्वं बृहद्भिरिति बृहद्भिः भानुभिरिति भानुभिः भासन् माहिगंसीः। तनुवा प्रजा इति प्राजाः समिधेति सम् इधा अग्निं दुवस्यत घृतैः बोधयत अतिथिम् एति अस्मिन् हव्या जुहोतना प्रप्रेति प्रा अयम् अग्निः भरतस्य शृण्वे एवीति यत् सूर्यः न रोचते बृहत् भाः अभीति यः पूर्वं पृतनासु तस्थौ दीदाय दैव्यः अतिथिः शिवः नः आपः देवीः प्रतीति गृह्णीत भस्म एतत् स्योने कृणुध्वम् यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवेशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा।